सर्वेभ्यः प्रणामाः। महर्षि व्यासदेव राष्ट्रीय प्राच्यविद्यागवेषणाकेन्द्रं व्यासपरिवारप्रायोजित शतज्ञानदीपव्याख्यानमालायाम् अस्यां 17 व्याख्यानं कूष्माण्डहोमविमर्शः इत्यस्मिन् विषये मया प्रस्तूयते। अस्मिन् भागे के विषयाः चर्चिताः इति आदौ वदामि। प्रथमम् उपोद्घातः, कर्मनामधेयं, कूष्माण्डहोमप्रसङ्गे तैत्तिरीयारण्यके प्रस्तुता आख्यायिका, होमानुष्ठानस्य क्रमः, अनुष्ठानकालश्च, यागहोमयोः भेदः अत्र प्रसङ्गे, प्रधानहोमे मन्त्रक्रमः, सङ्कल्पः, कतिपयमन्त्राणाम् अर्थावलोकनम् इति 8 विषयाः अत्र चर्चिताः भवन्ति। आगच्छन्तु पश्यामः। परमकारुणिकाः ऋषयः मनुष्यान् उद्धर्तुं वेदशब्दराशेः साक्षात्कारं कृत्वा इह जगतीतले प्रावर्तयन्। परम् अस्मिन् मनुष्यजन्मनि विविधानि पापानि ज्ञाताज्ञातरूपेण सम्भवन्ति। अस्माकं शुभफलप्राप्तये एतादृशानि पापान्येव विघ्नानि भवन्ति। अतः तत्तत्समये शुभकर्मणः आरम्भे कूष्माण्डहोमेन जुहुयात्। अनेन होमेन पापस्य निवृत्तिः भवति, तद्वारा इष्टप्राप्तिरपि भवति। वेदे कूष्माण्डहोमविषये इत्थं विहितमस्ति। कर्मादिश्वेतैर्जुहुयात् पूतो देवलोकान् समश्नुते इति। अपि च कूष्माण्डैर्जुहुयात् यो पूतै इव मन्येत इति। होमस्यास्य अनुष्ठानात् पूर्वं न्यूनातिन्यूनं 10 दिनात् प्रागेव यजमानेन कतिपयनियमाः पालनीयाः भवन्ति। यथा तल्पशय्यात्यागः, आहारे नियमाः, अपि च गायत्रीजपस्य आवृत्तिरपि अधिका स्यात् इत्यपि केचित् आचार्याः वदन्ति। कूष्माण्डानि इति अस्मिन् कर्मणि आहुतिप्रदाने उपयुज्यमानानां यद्देवादेवहेडनम् इत्यादिसूक्तानां नामानि भवन्ति। अतः कूष्माण्डहोमः इति नाम सम्पन्नम्। अस्मिन् मन्त्रे ये देवताः आहुतिभाजाः भवन्ति तेषां समूहस्य कूष्माण्डनामधेयम् इत्यपि केषाञ्चित् मतम्। कूष्माण्डशब्दव्युत्पत्तिं तैत्तिरीयारण्यकस्य भाष्यकर्ता श्रीमद्भट्टभास्करः इत्थं लिखति। कूष्मितं प्रतापितं ब्रह्माण्डं यत्तेजसा तानि कूष्माण्डानि इति। अत्र प्रधानहोमे यद्देवादेवहेडनम् इति 4 अनुवाकाः कूष्माण्डमन्त्राः इति उच्यन्ते। अत्र काचित् आख्यायिका निगदिता तैत्तिरीय आरण्यके। तत्पश्यामः। वातरशना हवाऋषयश्रमणा ऊर्ध्वमन्थिनो बभूवस्तान् ऋषयोऽर्थमायग्गस्ते निलायमचरग्गस्तेऽनुप्रविशुः कूष्माण्डानि तागस्तेष्वन्वविन्दन्। श्रद्धया च तपसा च तान् ऋषयो ब्रुवन् कथानिलायञ्च रथेति तर्षीनमब्रुवन्। नमो वोऽस्तु भगवन्तोऽस्मिन् धाम्निकेन वः सपर्यामेति तान् ऋषयो ब्रुवन् पवित्रन्नोऽब्रूत। येनारेपसस्यामेति त एतानि सूक्तान्यपश्यन्। यद्देवादेवहेडनं यददीव्यन् ऋणमहं बभूवायुष्टे विश्वतो ददधित्येतैराज्यञ्जुहुत वैश्वानराय प्रतिवेदयाम इत्युपतिष्ठत यदर्वाचीनमेनो भ्रूणहत्यायास्तस्मान्मोक्ष्यध्व इति। त एतैरजुहवुस्तेरेपसो भवन् कर्मादिश्वेतैर्जुहुयात् पूतो देवलोकान् समश्नुते इति तैत्तिरीय आरण्यके निगदितम्। को अर्थः अस्य इति पश्यामः। पुरा वातरशनानामकाः ऋषयः बभूवुः। ते ऋषयः कठोरतपस्यानिष्ठाः ऊर्ध्वरेताश्च आसन्। तान् वातरशनाख्यानां महर्षीणां सविधे अन्ये ऋषयः अर्थयितुम् अर्थात् ज्ञानम् अवाप्तुं समागताः। तदा एते वातरशनाः नामक ऋषयः ये आसन् ते
सूक्ष्मशरीरेण एतस्मिन् कूष्माण्डाख्यमन्त्रेषु प्राविशन्। सर्वे ऋषयः श्रद्धया तपसा च भूत्वा एतान् वातरशनाख्यान् ऋषीन् अन्विष्टवन्तः। वातरशना ऋषयः एतान् दृष्ट्वा पृष्टवन्तः, हे भगवन्तः, केन साधनेन वयं भवन्तं परिचरेम इति। तदा अन्ये ऋषयः अब्रुवन्, येन साधनेन वयं सर्वे अरेपसः अर्थात् पापरहिताः भवामः, तादृशं परमपवित्रं साधनम् अस्माकं कृते ब्रूहि इति। तदा वातरशनाः सहसा झटित्येव एतान् कूष्माण्डाख्यमन्त्रान् वक्तुं निश्चितवन्तः। ततः ते ऋषयः एतैः मन्त्रैः कूष्माण्डाख्यैः हुत्वा पापरहिताः अभवन्। ततः इदं कर्म विधत्ते, कर्मादिश्वेतैर्जुहुयात् इति। एतेन हुत्वा मनुष्याः सर्वपापात् मुक्तिं प्राप्य क्रियमाणकर्मणः फलम् अश्नुवन्ति। इत्थम् अत्र वैदिकी आख्यायिका माध्यमेन कूष्माण्डहोमस्य विधिः, तस्य महत्त्वं च प्रतिपादितम्। अथ कूष्माण्डहोमस्य अनुष्ठानप्रकारः अर्थात् अनुष्ठानस्य क्रमः कथं भवति इति पश्यामः। अनुष्ठानसमयश्च अस्य इत्थं निर्दिष्टः। पर्वणि अर्थात् अमावास्यायां पौर्णमास्यां वा अथ एकादश्यां वा उत अपि च स्व उचितशुभतिथौ ज्योतिषशास्त्ररीत्या उचिते तिथौ अनुष्ठेयः भवति। क्रियाः काः भवन्ति इति पश्यन्तु। सर्वप्रथमं प्रातःसन्ध्यादिनित्यक्रियाः, ततः कर्माङ्गतया नूतनयज्ञोपवीतधारणम्, अग्निसन्धानम्, औपासनहोमः, विश्वक्सेनाराधनम् अथवा विघ्नेश्वरपूजा, नवग्रहप्रीत्यर्थं हिरण्यदानम्, अभ्युदयश्राद्धं, नान्दीश्राद्धमित्यपि कथ्यते, पुण्याहवाचनं, विच्छिन्न औपासनाग्निसन्धानं, पञ्चगव्यप्राशनम्। एकादशतमे घट्टे कूष्माण्डहोमस्य प्रारम्भः भवति। कूष्माण्डहोमस्य अनुष्ठानात् परं स्विष्टकृत्होमः, कर्मसमृद्ध्यर्थं जयादिहोमः, चित्तञ्च चित्तिश्च इत्यादि मन्त्रेण, राष्ट्रभृत्होमः, ऋताशा ऋतधामाग्निः इति मन्त्रेण, अन्ते हिरण्यदक्षिणा, ततः परं ब्राह्मणभोजनम् इति शक्तश्चेत्। इत्थम् अत्र क्रियाकलापाः वर्तन्ते। अत्र अस्माभिः इदम् अवधेयं यत् कूष्माण्डाख्यं कर्म यद्वर्तते तत् होमकर्म भवति। अस्ति एव अत्र भेदः यागहोमयोः इति अवगन्तव्यम्। यागो नाम तिष्ठता अग्नौ आहुतिप्रदानं भवति। पुनः होमे उपविश्य अग्नौ आहुतिप्रदानं भवति। यागे वषट्कारेण अग्नौ हविः प्रक्षेपणं भवति, किञ्च होमे स्वाहाकारेण अग्नौ हविः प्रक्षेपणं भवति। यागः यजति शब्देन विहितः भवति, यथा दर्शपूर्णमासौ यजेत इत्यादि। होमो नाम जुहोति शब्देन विहितः भवति, यथा अग्निहोत्रं जुहुयात् इत्यादिषु। यागे याज्ञापुरोणवाक्यापठनं भवति, होमे याज्ञापुरोणवाक्यापठनं नास्ति। इत्थं यागहोमयोः कश्चन सूक्ष्मः भेदः वर्तते। अतः कूष्माण्डाख्यं कर्म होमकर्म इति अवगच्छन्तु। अत्र कात्यायनः अपि निगदति श्रौतसूत्रे तिष्ठद्धोमा वषट्कारप्रदाना याज्ञापुरोणवाक्यावन्तो यजतयः उपविष्टहोमा स्वाहाकारप्रदाना जुहोतयः इति। अस्तु, इदानीं प्रधानहोमे मन्त्रक्रमः कः इति पश्यामः। कति मन्त्राः भवन्ति प्रधानहोमे इति पश्यामः। प्रथमः आहुतिमन्त्रः तत्सवितुर्वरेण्यम् इति सवितृगायत्री एकार्क्, यद्देवा देवहेडनम् इत्यारभ्य अयानो देहि भेषजम् इति पर्यन्तम् 21 मन्त्राः, यददीव्यन् ऋणमहम् इत्यारभ्य यद्विलिष्टमिति पर्यन्तं 13 मन्त्राः, आयुष्टे विश्वतो दधत् इत्यारभ्य अवबाधतां दुरितानि विश्वा इति पर्यन्तं 17 मन्त्राः। अत्र यदि बौधायनाः चेत् 8 मन्त्राः अधिकाः भवन्ति। सिगंहे व्याघ्र उतजाप्रदाकौ इत्यारभ्य विश्वतस्परिस्वाहा इति पर्यन्तम् 8 मन्त्राः बौधायनमते अधिकाः भवन्ति। ततः परं वैश्वानराय प्रतिवेदयामो इत्यारभ्य
त्वगं हि वेत्थ यथा तथम् इति पर्यन्तं 13 मन्त्राः। इत्याहत्य यदि बौधायनाः न सन्ति चेत् प्रधानहोमे कूष्माण्डहोमे मन्त्रसङ्ख्या इत्थं निगदिता वर्तते। 65 मन्त्राः, यदि बौधायनाश्चेत् 73 मन्त्राः भवन्ति इति अवगच्छन्तु। अथ कूष्माण्डहोमस्य उदाहरणार्थं कूष्माण्डहोमस्य सङ्कल्पः अत्र प्रदत्तः वर्तते। तद् एकवारं पश्यन्तु। मन्त्रार्थावलोकनेन पुनश्च कूष्माण्डहोमस्य सङ्कल्पस्य अवलोकनेनैव अस्य कर्मणः महत्त्वं ज्ञातुं प्रभवन्ति। अतः अत्र उदाहरणार्थम् अत्र एकः सङ्कल्पः प्रस्तूयते मया। आदौ तावत् तिथिवारादि उक्त्वा ततः परं गोत्रसहितस्वनामग्रहणात् परं सपत्नीकस्य मम एतत्क्षणपर्यन्तं निर्देशपूर्वकं सम्भावितबुद्धिपूर्वक अबुद्धिपूर्वक अकृत्यकरण कृत्याकरण भगवदपचार भागवदपचार असह्यापचाररूप नानाविधान्यपचार अस्पृश्य स्पर्शन अभोज्यभोजन अपेयपान अपाङ्क्तेयसहभोजन अप्रवेश्य प्रवेशनादि असम्भाष्य सम्भाषणादि जनित भगवन्निग्रह संकल्प शान्तिद्वारा भ्रूणहत्यायाः अर्वाचीनानि एनांसि यावन्ति मयि सम्भवितानि तावताम् एनसां निर्हरणद्वारा भगवत्प्रीत्यर्थं सकृत् कूष्माण्डहोमं करिष्ये इति सामान्यरूपेण अत्र सङ्कल्पः ज्ञेयः। अत्र भेदाः स्वशाखारीत्या स्वसम्प्रदायरीत्या भवितुमर्हन्ति, तथापि सामान्यरूपेण इत्थम् अवगच्छन्तु। अथ सर्वाः अपि ऋचाः अत्र व्याख्यातुं न प्रभवामः। अतः कतिपयमन्त्राणां व्याख्याम् अत्र पश्यामः, ये मुख्याः सन्ति। सर्वप्रथमं यद्देवा देवहेडनम् इति प्रथमः मन्त्रः यः वर्तते तद्विषये पश्यामः। यद्देवा देवहेडनं देवासश्च क्रमा वयम् आदित्यास्तस्मान्मामुञ्चतर्तस्यर्थे नमामित इति। अयं कूष्माण्डहोमे प्रथमः मन्त्रः भवति। हे आदित्याः, अदितेः पुत्राः देवाः, देवहेडनं देवानां क्रोधकारणं यत् कर्म वयं कृतवन्तः तस्मात् पापात् अस्मान् मुञ्चत, अपि च अनेन होमेन अस्मान् प्राप्नुत इति अत्र निगद्यते। अग्रिमः मन्त्रः देवाजीवनकाम्या यद्वाचा नृतमूदिम तस्मान्न इह मुञ्चत विश्वे देवाः सजोषसः इति। हे देवाः, वयं जीवनकाम्या जीवनम् इच्छन्तः राजसेवादौ यत् असत्यभाषणं कृतवन्तः तस्मात् पापात् अस्मान् मुञ्चत। प्रतिदिनम् अस्माभिः बहिर्गम्यते, स्व उद्योगनिमित्तम् अस्माभिः असत्यभाषणं ज्ञाताज्ञातरूपेण अस्माभिः क्रियते एव। तादृश तस्मात् पापात् अस्मान् मुञ्चत इति अत्र अनेन मन्त्रेण प्रार्थ्यते। अथ अग्रिमः मन्त्रः यदा पिपेश मातरं पितरं पुत्रः प्रमुदितो धयन् अहिगंसितौ पितरौ मया तत् तदग्ने अनृणो भवामि इति। अयं मन्त्रः अतीव मार्मिक अर्थयुक्तः वर्तते। यदा अहं बालः आसं तदा स्तन्यपानसमये मातरं पीडितवान् अस्मि, अपि च पितरं स्वहस्तपाद उपघातेन पीडितवान्। तादृशसमये पितरौ अहिंसितौ स्याताम्। विविध एतादृशकष्टं सोढ्वा मां वर्धितवन्तौ पितरौ। अतः तेषां प्रति प्रत्युपकारः नैव भवति कदापि। तादृशप्रत्युपकारराहित्यपापात् मुक्त्वा अहम् अनृणो भवामि। एतादृशप्रत्युपकारराहित्यपापात् अस्मान् मोचयतु इति प्रार्थ्यते। अग्रिमः मन्त्रः इमं मे वरुणश्रुधी हवमद्या च मृडय त्वामवस्युराचके इति। हे वरुण, अस्माकम् आह्वानं शृणु। इमं मे वरुणश्रुधी हवम्, श्रुधी शृणु इत्यर्थः। अद्य मृडय, अद्य अस्मान् सुखं प्रापय। अहं च आत्मनः रक्षाम् इच्छन् त्वाम् अत्र आह्वयामि इत्यर्थः। अर्थात्
मदीयरक्षणनिमित्तं त्वामहम् अत्र आह्वये इति उच्यते। अग्रिमः मन्त्रः त्वन्नो अग्ने वरुणस्य विद्वान् देवस्य हेडो वयासि सीष्ठाः यजिष्ठो वह्नितमस्योषुचानो विश्वाद्वेषागंसि प्रमुमुग्ध्यस्मत्। वरुणस्य क्रोधनिवारणाय अग्निं प्रार्थ्यते, अर्थात् अत्र वरुणम् अग्निं च सः प्रार्थ्यते। यजिष्ठः अतिशयेन यष्टा यजिष्ठः, वह्नितमः अर्थात् वहतीति वह्निः, अत्यन्तं वह्निः वह्नितमः। अग्निः हविषः वोढा अस्ति, अतः वह्नितमः इति यजिष्ठः इति च अग्निरेव उच्यते। अतः अतिशयेन वोढा इत्यर्थे वह्नितमम् इत्युक्तं। तादृश हे अग्ने त्वं वरुणस्य क्रोधम् अवयासि सीष्ठाः अस्मद्विषये अपसारय। अस्मद्विषये यत् क्रोधं वरुणस्य सम्पन्नं तद् क्रोधम् अपसारय। अस्माकं सकाशात् विश्वाद्वेषांसि शुभकर्मप्रतिबन्धकानि पापानि दौर्भाग्यरूपेण यानि सन्ति तानि सर्वाणि दूरीकुरु इत्यर्थः। लोके अपि यः कश्चित् महान् वर्तते तस्य समीपे आत्मीयं यं कमपि उक्त्वा प्रेष्यते अस्माकं विषये कृपां कुरु इति, तद्वदेव अत्र बोध्यम्। अग्रिमः मन्त्रः यदीव्यनृणमहं बभूवादित्सन्वासञ्जगरजनेभ्यः अग्निर्मा तस्मादिन्द्रश्च संविधानौ प्रमुञ्चताम्। अहं पुत्रकळत्रादिरक्षणार्थं यदृणं स्वीकृतवान् स्वीकृतस्य ऋणस्य प्रत्यर्पणे अनिच्छया सञ्जगर इतस्ततः भ्रमणं कृतवान्। तादृशं येनः पापं सर्वम् अग्निः इन्द्रश्च मत्तः प्रमुञ्चताम्। यतोहि गृहरक्षणार्थं स्वकौटुम्बिकरक्षणार्थं कदाचित् ऋणस्वीकरणं ऋणस्य प्रत्यर्पणे अनिच्छा इत्यादि पापानि यानि सम्भवितानि तस्मात् सर्वस्मादेन सह अस्मान् प्रमुञ्चतु इति प्रार्थ्यते। अग्रिमः सङ्कुसुको विकुसुको निरुरुधो यश्च निःस्वनः ते स्मद्यक्ष्ममनागसो दूराद्दूरमचीचतम् इति। सङ्कुसुकः परापवादनशीलः, विकुसुकः परापवादनस्य विस्तारयिता, निरुरुधः क्लेशस्य प्रापयिता, निःस्वनः पिशुनः। एतादृशान् ते तादृशान् अनागसः पापरहिताः देवाः अस्मत्तः दूरं चातयन्तु विनाशयन्तु इति उच्यते। एतादृशाः ये पापिनः सन्ति ते अस्माकं समीपे मा गच्छन्तु, एतान् सर्वान् विनाशयन्तु इत्यर्थः। अग्रिमः आयुर्दा अग्ने हविषो जुषाणो घृतप्रतीको घृतयो निरेधि घृतं पीत्वा मधुचारुगव्यं पितेव पुत्रमभिरक्षतामिमम् इति। हे अग्ने त्वम् आयुर्दा असि, आयुषः प्रदाता असि, हविः सेवमानः, आघारादौ आज्येन हूयमानत्वात्। घृतमेव योनिः ज्वालोत्पत्तिस्थानम्, अतः त्वं घृतप्रतीकः। तादृशः त्वं मधु स्वादु गोसम्बन्धी घृतं पीत्वा इमं यजमानं पितेव परितः रक्ष। पिता यथा पुत्रं रक्षति तथा पितृस्थानीये त्वम् असि, पुत्रसदृशम् इमं यजमानं रक्ष इति प्रार्थ्यते। अग्रिमः एदन्नमद्यनृतेन देवा दास्यन्नदा आस्यन्नुत वा करिष्यन् यद्देवानां चक्षुष्यागो अस्ति यदेव किञ्च प्रतिचग्राहमग्निर्मा तस्मादनृणं कृणोतु इति। यद्देवानां चक्षुष्यागो अस्ति इति पदेन देवानां पुरतः आदित्यादिदेवानां पुरतः तिष्ठन् मूत्रविसर्गादि यत् पापं कृतं मया तत्सर्वं प्रमुच्य अग्निः माम् अनृणं करोतु। अत्र मन्त्रे यदुक्तं तदेव स्मृतावपि उद्धृतम् इति ज्ञातव्यं। यथा महाभारते अनुशासनपर्वणि प्रत्यादित्यं प्रत्यनिलं प्रतिगां च प्रतिद्विजं मेहन्ति ये च पापिष्ठाः ते भवन्ति गतायुषः इति। इत्थम् अतीव मार्मिकार्थयुक्तः अयं मन्त्रः। अग्रिमः यन्मया मनसा वाचा कृतमेनः कदाचन सर्वस्मान्मेलितो मूग्धि त्वगं हि वेत्थ यथा तथम् इति। उपस्थानमन्त्रे इयम् अन्तिमा ऋक् वर्तते। मया कदाचित् इह जन्मनि जन्मान्तरे वा मनसा वाचा कर्मणा च यदपि पापं कृतं
तस्मात् सर्वस्मात् पापात् अस्मान् मोग्धि अस्मान् मुञ्च पापनिवृत्तिं कारय यतो हि त्वं हि वेत्थ यथा तथं त्वं हि हे अग्ने त्वं हि कर्म अभिज्ञः त्वमेव असि त्वमेव जानासि पापस्य निवृत्तिः कथम् इति अतः अस्मिन् होमे सर्वत्र च ईडितः स्तुत्यः सन् अस्मान् पापमोचनद्वारा हे अग्ने रक्ष इति अग्निं प्रार्थ्यते। अत्र इदं वक्तव्यं यत् कतिपयमन्त्राणामेव अर्थावलोकनम् अस्माभिः अत्र कृतम्। इतोपि अत्र ज्ञातव्याः विषयाः बहवः सन्ति। अत्र अनुष्ठानक्रमे अनुष्ठानसमये मन्त्रोच्चारणप्रकारे विधौ अर्थात् अनुष्ठानविधौ सङ्कल्पादौ वा स्वशाखानुसारं स्वसूत्रानुसारं स्वसम्प्रदायानुसारं वा प्रभेदाः भवितुमर्हन्ति, किन्तु सामान्यरूपेण कर्मणः स्वरूपं तु इत्थमेव भवति। कूष्माण्डहोमस्य विधिः मन्त्राश्च तैत्तिरीय आरण्यकस्य द्वितीयप्रश्ने तृतीयानुवाकात् आरभ्य अष्टमानुवाकपर्यन्तं क्रमेण अभिहिताः सन्ति। यदि सर्वेषाम् अपि मन्त्राणां विषये अर्थजिज्ञासा वर्तते तर्हि श्रीसायण भट्टभास्करादिभाष्यं द्रष्टुं शक्नुवन्ति। अन्ते अहम् आचार्य हरेकृष्णशतपथिवर्येभ्यः ये च अस्य शतव्याख्यानमालायाः अध्यक्षाः सन्ति तेभ्यः प्रणामान् विनिवेदयामि। अपि च राष्ट्रीयसंस्कृतविश्वविद्यालयस्य साहित्यविभागस्य आचार्याः आचार्य सत्यनारायण आचार्यवर्येभ्यः आचार्य राधागोविन्दत्रिपाठिवर्येभ्यः कार्तज्ञं निवेदयामि। अपि च विशेषरूपेण मम हार्दिकीं कृतज्ञताम् अस्य व्याख्यानकार्यक्रमस्य संयोजकेभ्यः डाक्टर् बुद्धेश्वर षडङ्गिवर्येभ्यः सप्रणामं कार्तज्ञं विनिवेद्य अहम् अत्र उपसंहरामि। धन्यवादः।